श्रीपञ्चदेवता स्तोत्रम्। श्रीगणेशाय नमः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान्।
कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरं वान् प्रणमाम्यहम् दिव्य रूपानेक रूपान् नाना रूपान् नमस्कृतान् शिवाशंकर हेरंब विष्णु सूर्यान् नमाम्यहम् नित्यानंद संदोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शंभो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरं वान् प्रणमाम्यहम् दिव्य रूपानेक रूपान् नाना रूपान् नमस्कृतान् शिवाशंकर हेरंब विष्णु सूर्यान् नमाम्यहम् नित्यानंद संदोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शंभो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरं वान् प्रणमाम्यहम् दिव्य रूपानेक रूपान् नाना रूपान् नमस्कृतान्
शिवाशङ्कर हेरम्ब विष्णुसूर्यान्नमाम्यहं नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान्नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान्नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम्
सूर्य विष्णु शिवा शंभो विघ्न राजाभिधान सुरान एक रूपान सदा वंदे सुख संदोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरं वान् प्रणमाम्यहम् दिव्य रूपानेक रूपान् नाना रूपान् नमस्कृतान् शिवा शंकर हेरंबा विष्णु सूर्यान् नमाम्यहम् नित्यानंद संदोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शंभो विघ्न राजाभिधान सुरान एक रूपान सदा वंदे सुख संदोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरं वान् प्रणमाम्यहम् दिव्य रूपानेक रूपान् नाना रूपान् नमस्कृतान् शिवा शंकर हेरंबा विष्णु सूर्यान् नमाम्यहम् नित्यानंद संदोहा दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शंभो विघ्न राजाभिधान सुरान् एक रूपान् सदा वंदे सुख संदोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः
गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुद्भावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुद्भावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुद्भावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः
विष्णु शंभु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरं वान् प्रणमाम्यहम् दिव्य रूपानेक रूपान् नाना रूपान् नमस्कृतान् शिवाशंकर हेरंब विष्णु सूर्यान् नमाम्यहम् नित्यानानंद संदोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शंभो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकम् वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वन्दे विष्णुद्भावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरं वान् प्रणमाम्यहम् दिव्य रूपानेक रूपान् नाना रूपान् नमस्कृतान् शिवाशंकर हेरंब विष्णु सूर्यान् नमाम्यहम् नित्यानानंद संदोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शंभो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकम् वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पंचदेवान् नमस्कृतान् वन्दे विष्णुद्भावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरं वान् प्रणमाम्यहम् दिव्य रूपानेक रूपान् नाना रूपान् नमस्कृतान् शिवाशंकर हेरंब विष्णु सूर्यान् नमाम्यहम्
नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान्
एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शम्भु शिवासूय गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्यविष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं
वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशंकर हेरंब विष्णु सूर्यान् नमाम्यहम् नित्यानंद संदोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शंभो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्न रूपान् लोकरक्षण तत्परान् शिव विष्णु शिवासूर्य हेरंवान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशंकर हेरंब विष्णु सूर्यान् नमाम्यहम् नित्यानंद संदोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शंकरेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्य विष्णु शिवा शंभो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्ण करे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देव पंचकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विष्णुदभावेने शाम्बेने करदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महोजसः विष्णु शंभु शिवासूय गणेशाख्यान् नमाम्यहम्
एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरं वान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान्नम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान्नमाम्यहम् सूर्य विष्णु शिवा शम्भो विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहितेषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यतास्त्रमाः।